सर्वेभ्यः हार्दं स्वागतम्। उभयभारती शास्त्रार्थसभां गणपतिस्तुत्या आरभते मैत्रेयी गुरुकुलस्य छात्रा श्रीलक्ष्मीः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम् परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम। गुणातीतमानं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम। जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं गुणेशं गणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम। कार्यक्रमस्य आदौ सत्राध्यक्षाणां सारस्वत अतिथीनां च परिचयं कृत्वा स्वागतीकर्तुम् इच्छामि। प्रोफेसर शिवानी वी महोदया इयं चिन्मय अंतर्राष्ट्रीय प्रतिष्ठान शोध संस्थानम् एर्नाकुलम् इत्यस्मिन् उपनिदेशकपदं हैदराबाद विश्वविद्यालयस्य संस्कृत अध्ययन विभागे अतिथि प्राध्यापकत्वेन कार्यनिर्वहणं तथा च शाब्दबोध भाषा प्रौद्योगिक विभागे राष्ट्रीय संस्कृत विश्वविद्यालये तिरुपतौ अतिथि अध्यापकत्वेन तथा च हैदराबाद विश्वविद्यालयस्य संस्कृत अध्ययन विभागे वरिष्ठ भाषा विज्ञानी रूपेण च कार्यनिर्वहणं कृत्वा प्रकृते कर्नाटक संस्कृत विश्वविद्यालये शास्त्रविद्यायाः डीन् रूपेण तथा च व्याकरण विभागस्य अध्यक्षत्वेन IQAC इत्यस्य निदेशकत्वेन कार्यं निर्वहन्ती अस्ति। अपि च तया बहवः अनुसन्धानलेखाः प्रकाशिताः सन्ति। अनेकासु अन्ताराष्ट्रीय राष्ट्रीय संगोष्ठीषु तस्य निर्वाहकत्वेन सहभागित्वेन च कार्यं क्रियमाणं विद्यते। तथा च NLP यद्विद्यते तद्विषये मशीन् लर्निंग विषये च बहवः लेखाः प्रकाशिताः सन्ति। एतासाम् उभयभारती शास्त्रसभायै हार्दं स्वागतं व्याहरामि। अपि च सारस्वत अतिथित्वेन आगतानां डॉक्टर KS कृष्णाचार्याणां संक्षिप्त परिचयं कृत्वा स्वागतीकर्तुम् इच्छामि। एते व्याकरण न्याय वेदान्तेषु कृतभूरि परिश्रमाः कंची वेदांत सभायाम् इत्युक्तौ तेनाली सभायां व्याकरण रत्न बिरुदांकिताः श्री श्री विश्वेशतीर्थ स्वामिभ्यः न्यायसुधा विद्वान् इति बिरुदांकिताः। अपि च श्री श्री विश्वेशतीर्थ स्वामी चरणानां पंचम पर्याये आयोजित सुधामंगल महोत्सवे जिज्ञासाधिकरणस्य 400 पंक्तियुतायाः सुधायाः शलाका परीक्षाम् अददुः। अपि च बहवः ग्रन्थाः एतैः विश्लेषिताः कन्नड भाषायाम् अनूदिताश्च सन्ति। पाठप्रवचनादिषु नित्यं रताः शिष्यवत्सलाश्च सन्ति। एतेभ्योऽपि कार्यक्रमस्य सभायाश्च परतया स्वागतं हार्दं व्याहरामि। आगतेभ्यः सर्वेभ्योऽपि सस्नेहं स्वागतं व्याहरामि। सभायाः उभयभारती शास्त्रार्थ सभायाः आरम्भात् प्राक् किञ्चित् कथयितुम् इच्छामि। तत्र सर्वेभ्योऽपि ज्ञायते एव भारतीय परम्परायां महिला वाक्यार्थस्य माहात्म्यं प्रसिद्धं विद्यते। तस्य अन्तर्राष्ट्रीयत्वेन प्रस्तुतिः नेपालदेशेषु आयोजितस्य विश्व संस्कृत सम्मेलनस्य एकस्मिन् दिने केन्द्रीय विश्वविद्यालय पक्षतः प्रस्तुतिः कृता आसीत्। तत्र तावत् तदा समानहृदयानां कासाञ्चन महिलानां परस्पर परिचयो जातः।
आयोज्यमाना विद्यते तस्याः सभायाः आरम्भो भवतु इति समानं चिन्तनं सर्वासां मनसि तदा उत्पन्नं सः कार्यक्रमः तदा आयोजितः इति कृत्वा तदनन्तरं एतस्याः सभायाः उभया भारती शास्त्रार्थ सभायाः उद्घाटनं कर्तुं सत्राध्यक्षत्वेन आगच्छन्तु इति यदा अस्माभिः शिवानी महोदया प्रार्थिता तदा तावत् तया ससन्तोषेण तदङ्गीकृतं न केवलं तावत् भारतीय विद्वत् परिषदः अङ्गत्वेन एका समीचीना वेदिकापि कल्पिता तस्मात् प्रकृते उभयभारती शास्त्रार्थ सभा या विद्यते सा भारतीय विद्वत् परिषदः अङ्गत्वेन आरभ्यमाणा विद्यते। इयं च सभा शास्त्राध्येतॄणां छात्राणां महिलानां च स्वबोध परिशुद्ध्यर्थं शास्त्रपरम्परायाः अनुवर्तनार्थं आयोजिता विद्यते। तत्र भवतां समेषामपि पुनः हार्दं स्वागतं व्याहरामि। अद्य तावत् पयोजा पल्लक्की विष्णुप्रिया इति एताभ्यां वाक्यार्थः क्रियते। आदिमा पयोजा पल्लक्की एषा तावत् डॉक्टर सत्यनारायणाचार्याणां नैकट्ये न्यायशास्त्रस्य अध्ययनं कुर्वती अस्ति। प्रकृते तस्याः पञ्चलक्षण्याः पर्यन्तम् अध्ययनं चलति। तथा च दिनकरी पर्यन्तं नगरपरीक्षा दत्ता विद्यते। अद्य तया साकल्यघटितलक्षण परित्यागे दोषानुशीलनम् इत्ययं विचारः वाक्यार्थसभायां निरूप्यते। अपरा च विष्णुप्रिया एतया प्रोफेसर रंगनाथन आचार्याणां नैकट्ये साहित्यशास्त्रस्य अध्ययनं कृतं। प्रकृते राष्ट्रीय संस्कृत विश्वविद्यालये PhD अध्ययने निरता अस्ति। अद्य मुक्तावल्यनुसारेण पक्षता विचारः निरूप्यते। तत्र आचार्याणां सारस्वत अतिथीनां निकटे एकं निवेदनमस्ति। यदा विषयस्य निरूपणम् एकया समाप्यते तदुत्तरं प्रश्नान् पृच्छन्तु इति। अधुना प्रथमवाक्यार्थः आरभ्यते पयोजया। सर्वेभ्यः प्रणामाः। नमः कणाद गौतमादिभ्यस्तर्क विद्या संप्रदाय कर्तृभ्यः वंशऋषिभ्यः महद्भ्यो गुरुभ्यः। अधुना अहं पञ्चलक्षण्यनुसारेण चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणं प्रति कुतः गतम् इत्यस्मिन् विचारे किञ्चित् वक्तुम् इच्छामि। तत्र आदौ चतुर्थलक्षणम् एवं वर्तते, सकलसाध्याभावनिष्ठ अभावप्रतियोगित्वम् इति। पर्वतो वह्निमान् धूमात् इत्यत्र समन्वयं करोमि। साध्यं वह्निः सकलसाध्याभावः वह्न्यभावः, तादृशवह्न्यभावस्य अधिकरणं ह्रदः, तद्वृत्तिः यः हेत्वभावः इत्युक्ते तद्वृत्तिः यः हेत्वभावः धूमाभावः, तत्प्रतियोगित्वं धूमे इति समन्वयः। एवं धूमवान् वह्नेः इत्यत्र अतिव्याप्तिरपि नास्ति। साध्यं धूमाभावः, साध्याभावस्य अधिकरणम् अयोगोलकं, तद्वृत्तिः यः हेत्वभावः इत्युक्ते तत्र वह्न्यभावः स्वीकर्तुं न शक्यते। तर्हि उदासीन अभावः स्वीकर्तव्यः। तत्प्रतियोगित्वम् उदासीने न तु वह्नौ इत्यतः तत्र अतिव्याप्तिः नास्ति। परन्तु एतादृशलक्षणस्य एतद्रूपवान् एतद्रसात् इत्यत्र अव्याप्तिः भवति। तत्र साध्ये साध्याभाववति च साकल्यं विशेषणं दत्तं वर्तते। साकल्यं नाम अशेषत्वे सति साकल्यं नाम तत्र अनेकत्वे सति अशेषत्वरूपसाकल्यम् अत्र विवक्षितं वर्तते। तर्हि साध्याभावः नाम वह्न्यभावः, अत्र एतद्रूपवान् एतद्रसात् इत्यत्र एतद्रूपाभावः। तादृश एतद्रूपाभावे अनेकत्वे सति अशेषत्वरूपसाकल्यम् अप्रसिद्धं भवति। अतः अत्र साध्ये साकल्यम् अप्रसिद्धम् इत्यतः अत्र अव्याप्तिः भवति इति। तत्र पूर्वं चतुर्थलक्षणे एवम् उक्तमासीत्, एकं वा साध्याभावे साकल्यं विशेषणीयम्, अथ
अथवा साध्यनिष्ठप्रतियोगितायां साध्यतावच्छेदक सम्बन्धावच्छिन्नत्वं निवेशनीयम् इति। तर्हि प्रकारान्तरम् अनुस्रियते चेत् तर्हि तत्र साध्यतावच्छेदकसम्बन्धावच्छिन्न नाम समवायसम्बन्धावच्छिन्न एतद्रूपाभावः तत्र लक्षणघटकः साध्याभावः भवति इत्यतः तत्र साध्ये साकल्यम् अप्रसिद्धं भवति चेदपि तत्र अव्याप्तिः वारयितुं शक्यते इति। तर्हि एतद्रूपवान् एतद्रसात् इत्यत्र अधुना अव्याप्तिः नास्ति, परन्तु तत्र वस्त्रं एतद्घटभिन्नं पटत्वात् इत्यत्र अव्याप्तिः भवति। तत्र साध्याभावः एतद्घटत्वाभावः तादृशसाध्याभावस्य अधिकरणम् एतद्घटः भवति। साध्याभाववती साकल्यम् अधुना अप्रसिद्धं भवति। एतद्घटे तत्र अनेकत्वे सति अशेषत्वरूपसाकल्यं नास्ति इत्यतः तत्र अव्याप्तिः। अतः तत्र अव्याप्तिवारणार्थमेव चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणं प्रति गमनीयम् इति चेत् तदानीम् उच्यते साकल्यं नाम अशेषत्वमात्रं वदामः, अनेकत्वे सति अशेषत्वम् इति मास्तु। तर्हि तत्रापि एतद्घटे अनेकत्वं नास्ति चेदपि तत्र अशेषत्वं वर्तते इत्यतः अशेषत्वरूपसाकल्यं प्रसिद्धमेव भवति इति तत्रापि अधुना अव्याप्तिः नास्ति इति चेत् अतः तत्र तृतीयं स्थलम् एवं दीधितिकारैः प्रदर्श्यते। ह्रदः धूमत्वावच्छिन्नप्रतियोगिताक अभावव्याप्यवान् वह्न्यभावात् इति। अत्र साध्यम् एवं वर्तते धूमत्वावच्छिन्नप्रतियोगिताक अभावव्याप्यम् इति। तर्हि अत्र धूमाभावस्य व्याप्याः इत्युक्ते तत्र ह्रदत्वादिकं स्वीकर्तुं शक्यते। तर्हि तादृश साध्यस्य अधिकरणं ह्रदादिकं भवति। साध्याभावः इत्यनेन निर्धूमत्वव्याप्याभावः नाम धूमत्वावच्छिन्नप्रतियोगिताकाभावव्याप्याभावः तादृश अभावस्य अधिकरणं नाम ह्रदत्वादिकं यत्र नास्ति तद् अधिकरणतया स्वीकर्तुं शक्यते। इत्युक्ते पर्वतादिकं भवति। तद्वृत्तिः यः हेत्वभावः, हेतुः वह्न्यभावः, हेत्वभावः इत्युक्ते वह्न्यभावाभावः, स च वह्न्यस्वरूपः भवति। एतादृश वह्न्यात्मक अभावस्य पर्वतीयवह्न्यस्वरूपत्वं महानसीयवह्न्यस्वरूपत्वम् एवं तत्र वक्तुं शक्यते। तर्हि यावद् विपक्षवृत्तिः यः हेत्वभावः अधुना अप्रसिद्धः भवति। इदानीं साध्याभावाधिकरणं यदि पर्वतः स्वीक्रियते तर्हि तद्वृत्तिः यः हेत्वभावः इत्युक्ते पर्वतीयवह्न्यात्मकहेत्वभावः स्वीकर्तुं शक्यते चेदपि महानसीयवह्न्यात्मकहेत्वभावः तत्र न लभ्यते। अतः यावद् विपक्षवृत्तिः न भवति अयं हेत्वभावः इत्यतः अत्र अव्याप्तिः भवति। अतः एव चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणं प्रति गमनीयम् इति। इदानीम् अत्र विचारः आरभ्यते। इदानीं लक्षणघटकः हेत्वभावः हेत्वत्यन्ताभावत्वेन रूपेण विवक्षितः इति उक्त्वा तत्र अव्याप्तिः प्रदर्शिता। यदि सः हेत्वभावः हेतुभेदत्वेन स्वीक्रियते तर्हि तत्र अव्याप्तिः न भवति इति। हेतुभेदः नाम वह्न्यभावभेदः स्वीकर्तव्यः। पूर्वं यथा उक्तं तद्वत् साध्याभावस्य अधिकरणं पर्वतादिकं भवति। तद्वृत्तिः यः हेतुभेदः नाम वह्न्यभावभेदः तादृशभेदः तत्र प्रसिद्ध्यति। वह्न्यभावभेदः वह्न्यभावं विहाय सर्वत्रापि वर्तते। तर्हि यावत् साध्याभावाधिकरणं वर्तते तन्निरूपितवृत्तित्वम् अधुना हेतुभेदात्मक वह्न्यभावभेदे वक्तुं शक्यते। तर्हि तत्र यावद् विपक्षवृत्तिः यः हेत्वभावः नाम वह्न्यभावभेदः तत्प्रतियोगित्वं वह्न्यभावे इत्यतः अधुना अव्याप्तिः नास्ति इति। इदानीम् अत्र केचित्काराः एवं वदन्ति। तत्र केचित्काराणाम् आशयः एवं वर्तते। चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणानुधावने इदं स्थलं प्रदर्शनीयं नाम अत्र अव्याप्तिः भवति इति। स्थलम् एवं वर्तते। ह्रदः वह्न्यभावान्यत्वविशिष्टनिर्धूमत्वव्याप्यं वह्न्यभावान्यत्वविशिष्टवह्न्यभावात् इति। साध्यं वह्न्यभावान्यत्वविशिष्टनिर्धूमत्वव्याप्यं नाम वह्न्यभावान्यत्वविशिष्टधूमत्वावच्छिन्नप्रतियोगिताकाभावव्याप्यम् इति। अत्र साध्याभावः वह्न्यभावान्यत्वविशिष्टनिर्धूमत्वव्याप्यं
व्याप्यत्वरूपविशेष्यं वर्तते चेदपि वह्यभावान्यत्वं तत्र नास्ति। वह्यभावे वह्यभावः एव वर्तते, न तु तदन्यत्वम् इत्यतः विशेषणाभावप्रयुक्त विशिष्टाभावस्य अधिकरणम् अधुना वह्यभावः भवति। तद्वृत्तिः यः हेत्वभावः इत्युक्ते वह्यभावान्यत्वविशिष्ट वह्यभावाभावः स्वीकर्तव्यः। अत्र यदि इदानीं पूर्वं किमुक्तं, हेतुभेदत्वेन हेत्वभावः विवक्ष्यते इति उक्तं, तर्हि अत्रापि हेतुभेदत्वेन हेत्वभावः विवक्ष्यते इति यदि उच्यते तर्हि वह्यभावान्यत्वविशिष्ट वह्यभावस्य विशिष्टं शुद्धात् नातिरिच्यते इत्यतः शुद्धवह्यभावस्वरूपत्वम् आगच्छति। तादृश वह्यभावभेदः साध्याभावाधिकरणे वह्यभावे अधुना नास्ति। तर्हि साध्याभावाधिकरणवृत्तिः यः हेतुभेदः इत्युक्ते वह्यभावभेदः स्वीकर्तुं न शक्यते। उदासीन कश्चन भेदः स्वीकर्तव्यः, तत् प्रतियोगित्वम् उदासीने न तु वह्यभावान्यत्वविशिष्ट वह्यभावे इत्यतः तत्र अव्याप्तिः भवति इति केचित्काराणाम् आशयः। अत्र एकः प्रश्नः आगच्छति, हेतुभेदत्वेन कुतः हेत्वभावः, हेत्वत्यन्ताभावत्वेन एव स्वीकुर्मः इति चेत् तदानीं किं भवति, साध्याभावाधिकरणं वह्यभावः, तद्वृत्तिः यः हेत्वभावः सः हेत्वत्यन्ताभावत्वेन रूपेण विवक्षितः, नाम वह्यभावान्यत्वविशिष्ट वह्यभावाभावः। एतादृशविशिष्टाभावः साध्याभावाधिकरणे प्रसिद्ध्यति। साध्याभावाधिकरणे वह्यभावे वह्यभावः नाम विशिष्टं तत्र विशेष्यम् अस्ति चेदपि पुनः विशेषणं वह्यभावान्यत्वं तत्र नास्ति। तर्हि विशेषणाभावप्रयुक्त विशिष्टाभावः साध्याभावाधिकरणे प्रसिद्ध्यति। तत् प्रतियोगित्वं हेतौ अस्ति इत्यतः अत्र अव्याप्तिः नास्ति खलु इति चेत् तत्र उच्यते, प्राचीनाः एवं वदन्ति, विशिष्टाभावस्य विशेष्याभाव विशेषणाभाव उभयस्वरूपत्वम् इति। तर्हि अत्र विशिष्टाभावः वह्यभावान्यत्वविशिष्ट वह्यभावाभावः, एतादृश अभावस्य विशेष्याभाव विशेषणाभाव उभयस्वरूपत्वं वक्तव्यं भवति। विशेष्यं वह्यभावः, तस्य अभावः नाम वह्यभावाभावः वह्यस्वरूपः, तदनन्तरं विशेषणाभावः वह्यभावान्यत्वाभावः नाम वह्यभावभेदाभावः, भेदाभावः भेदीय प्रतियोगितावच्छेदकस्वरूपः। तर्हि अत्र भेदस्य प्रतियोगी वह्यभावः, तत्र अवच्छेदकं वह्यभावत्वं। तर्हि वह्यभावत्वस्वरूपः भवति वह्यभावान्यत्वविशिष्ट वह्यभावान्यत्वाभावः। तर्हि विशेष्याभावः विशेषणाभाव उभयस्वरूपत्वं नाम वह्यभावत्व वह्नि उभयस्वरूपत्वम् आगच्छति एतादृशविशिष्टाभावस्य। तर्हि प्रकृते साध्याभावस्य अधिकरणं वह्यभावः, तद्वृत्तिः यः हेत्वभावः स च हेत्वत्यन्ताभावत्वेन विवक्षितः। तर्हि तादृश अभावः इत्युक्ते वह्यभावत्व वह्नि उभयस्वरूपात्मकः अभावः। तादृश अभावस्य पुनः यावद्विपक्षवृत्तित्वम् अत्र वक्तुं न शक्यते, अतः अत्र अव्याप्तिः भवत्येव इति तत्र आक्षेपः। परन्तु तत्र एवमुच्यते, तादृश इदानीं तर्हि तत्र अव्याप्तिः अस्ति इति चेत् तत्र एवमपि अभावः स्वीकर्तुं शक्यते इति। नाम तत्र इदानीम् अव्याप्तिः प्रदर्शनीया, तर्हि अव्याप्तिप्रदर्शनार्थं लक्षणघटकः हेत्वभावः विषयिता सम्बन्धावच्छिन्न प्रतियोगिताक वह्यभावान्यत्वविशिष्ट वह्यभावान्यत्वविशिष्ट वह्यभावनिष्ठ विषयिता सम्बन्धावच्छिन्न प्रतियोगिताक अभावः स्वीक्रियते। एतादृश अभावस्य प्रतियोगितावच्छेदकसम्बन्धः विषयितासम्बन्धः वर्तते। अधुना प्राचीनमतानुसारेण विशिष्टाभावः विशेष्याभाव विशेषणाभाव उभयस्वरूपः इति उक्तम्। परन्तु तादृश उभयस्वरूपत्वं कदा वक्तुं शक्यते इति चेत् यदि वैशिष्ट्यघटकसम्बन्धः तत्र प्रतियोगितावच्छेदकसम्बन्धः भवति, विशिष्टाभावस्य प्रतियोगितावच्छेदकसम्बन्धः यदि वैशिष्ट्यघटकसम्बन्धः भवति, तादृशप्रतियोगिताकविशिष्टाभावः एव विशेष्याभाव विशेषणाभाव उभयस्वरूपः इति वक्तुं शक्यते। अत्र वह्यभावान्यत्ववैशिष्ट्यं वह्यभावे सामानाधिकरण्यसम्बन्धेन स्वरूपघटितसामानाधिकरण्यसम्बन्धेन प्रदर्श्यते। तर्हि वैशिष्ट्यघटकसम्बन्धः अधुना स्वरूपसम्बन्धः, तादृशस्वरूप
स्वरूपसम्बन्धावच्छिन्न प्रतियोगिता का विशिष्टाभावः एव विशेष्याभाव विशेषणाभाव उभयस्वरूपः भवति। अधुना यः अभावः स्वीकृतः सः विषयितासम्बन्धावच्छिन्न प्रतियोगिताकः वर्तते। तर्हि अयम् अभावः अतिरिक्तः एव इति वक्तव्यं, न तु तत्र किं विशेष्याभाव विशेषणाभाव स्वरूपात्मकः इति। तर्हि एतादृश अभावः अधुना अतिरिक्तः वर्तते। अपि च यावद्विपक्षवृत्तिरपि भवति। कथं विषयितासम्बन्धेन वह्न्यभावान्यत्वविशिष्टवह्न्यभावस्य अधिकरणं ज्ञानं भवति, तदभावस्य अधिकरणं ज्ञानं विना सर्वे पदार्थाः भवन्ति। तर्हि साध्याभावाधिकरणं यत् सकलं तद्वृत्तिः यः अभावः सः विषयितासम्बन्धावच्छिन्न प्रतियोगिताक वह्न्यभावान्यत्वविशिष्टवह्न्यभावाभावः भवति। तत्प्रतियोगित्वं तर्हि इदानीं किं तादृश अभावः स्वीकर्तुं शक्यते। तत्प्रतियोगित्वमेव वह्न्यभावान्यत्वविशिष्टवह्न्यभावाभावे वर्तते इत्यतः तत्प्रतियोगित्वं वह्न्यभावान्यत्वविशिष्टवह्न्यभावे हेतौ वर्तते इत्यतः अधुना अत्र अव्याप्तिः नास्ति इति। परन्तु अत्र एवमुच्यते, तर्हि पूर्वं किमुक्तं विशेष्याभाव विशेषणाभाव स्वरूपात्मकमेव भवति, अतः तत्र पुनः अव्याप्तिः तदवस्था इति उक्तं। परन्तु यदि तत्र विषयितासम्बन्धावच्छिन्न प्रतियोगिताक अभावः स्वीक्रियते तर्हि तादृश अभावीय प्रतियोगित्वं हेतौ वर्तते, अतः अधुना अव्याप्तिः नास्ति इति। परन्तु अत्र प्रतियोगितावच्छेदकसम्बन्धः विषयितासम्बन्धः स च वृत्ति अनियामकः वर्तते। इदानीं वृत्ति अनियामकसम्बन्धः अत्र प्रतियोगितावच्छेदकसम्बन्धः भवितुं नार्हति, अतः अत्र विषयितासम्बन्धावच्छिन्न प्रतियोगिताकः अयम् अभावः लक्षणघटकः न भवति। तत्प्रतियोगित्वं हेतौ अस्ति इति प्रदर्शयितुं न शक्यते, अव्याप्तिः तदवस्था एव भवति इति। तर्हि तत्र उच्यते, अस्तु विषयितासम्बन्धः तत्र वृत्ति अनियामकः भवति चेदपि वृत्तिनियामकः संयोगादिरूपव्यधिकरणसम्बन्धः तत्र प्रसिद्ध्यति। तादृशसम्बन्धावच्छिन्न प्रतियोगिताक वह्न्यभावान्यत्वविशिष्टवह्न्यभावाभावमादाय अत्र अव्याप्तिः वारयितुं शक्यते इति। तत्र एवं वर्तते, व्यधिकरणसम्बन्धावच्छिन्न प्रतियोगिताक अभावः केवलान्वयी। तर्हि तादृश अभावः यावद्विपक्षवृत्तिः भवति, एवञ्च अभावीय प्रतियोगितावच्छेदकसम्बन्धः संयोगरूपव्यधिकरणसम्बन्धः वर्तते, नाम स च स्वरूपसम्बन्धातिरिक्तसम्बन्धः। तर्हि एतादृश अभावस्य अतिरिक्तत्वमपि वक्तुं शक्यते इत्यतः अत्र कोऽपि क्लेशः नास्ति। तर्हि साध्याभावाधिकरणं वह्न्यभावः, तद्वृत्तिः यः अभावः संयोगरूपव्यधिकरणसम्बन्धावच्छिन्न प्रतियोगिताक वह्न्यभावान्यत्वविशिष्टवह्न्यभावाभावः, तत्प्रतियोगित्वं वह्न्यभावान्यत्वविशिष्टवह्न्यभावे इति अधुना अव्याप्तिः नास्ति खलु इति चेत् अत्र एवं चिन्तनीयम्। पूर्वं हेत्वभावे प्रतियोगि वैयधिकरण्यं निविष्टमासीत्। तत्र प्रतियोगि वैयधिकरण्यशरीरे प्रतियोगिनिष्ठ आधेयतायां प्रतियोगितावच्छेदकावच्छिन्नत्वं वर्तते। तर्हि तच्च प्रतियोगितावच्छेदकं हेतुतावच्छेदकं भवेत्। अत्र हेतुतावच्छेदकं किमस्ति? वह्न्यभावान्यत्वविशिष्टवह्न्यभावत्वं वर्तते। तर्हि वह्न्यभावान्यत्वविशिष्टवह्न्यभावत्वावच्छिन्न प्रतियोग्यनधिकरणवृत्तित्वविशिष्टः यः हेत्वभावः सः एव अत्र ग्राह्यः। परन्तु अत्र किं भवति? वह्न्यभावान्यत्वविशिष्टवह्न्यभावनिष्ठ संयोगरूपव्यधिकरणसम्बन्धावच्छिन्न प्रतियोगिताकः अयं हेत्वभावः, तादृश हेत्वभावे प्रतियोगि वैयधिकरण्यं, तत्र प्रतियोगिनिष्ठ आधेयतायां हेतुतावच्छेदकावच्छिन्नत्वं नाम प्रतियोगितावच्छेदकावच्छिन्नत्वं वक्तव्यम्। हेतुतावच्छेदकं वह्न्यभावान्यत्वविशिष्टवह्न्यभावत्वं, परन्तु अत्र लाघवेन प्रतियोगितावच्छेदकम् अभावत्वं केवलं भवति। तर्हि तादृश प्रतियोगितावच्छेदकावच्छिन्न प्रतियोग्यनधिकरणवृत्तित्वविशिष्टः अयं हेत्वभावः न भवति। नाम एतादृश संयोगरूपव्यधिकरणसम्बन्धावच्छिन्न प्रतियोगिताकः अयं विशिष्टाभावः प्रतियोगिसमानाधिकरणः एव भवति, न तु प्रतियोगिव्यधिकरणः। अतः एतादृश अभावमादाय अपि अत्र अव्याप्तिः वारयितुं न शक्यते इति चेत् तत्र एवं वक्तुं शक्यते, तत्र प्रतियोगितावच्छेदकम् अभावत्वम् इत्युक्तम्।
अवच्छेदकत्वं कीदृशं स्वरूपसम्बन्धरूप अवच्छेदकत्वं स्वरूपसम्बन्धरूप अवच्छेदकत्वमेव तादृशं वर्तते यदि अनतिरिक्तवृत्तित्वरूप अवच्छेदकत्वं विवक्ष्यते तर्हि तर्हि तत्र अनतिरिक्तवृत्तित्वरूप अवच्छेदकत्वं विवक्ष्यते चेत् तर्हि तत्रापि वन्यभावान्यत्वविशिष्टवन्यभावत्वस्य अवच्छेदकत्वं वक्तुं शक्यते तर्हि तादृशप्रतियोगितावच्छेदकावच्छिन्नप्रतियोग्यनधिकरणवृत्तित्वविशिष्टः हेत्वभावः तत्र लभ्यते तत्प्रतियोगित्वं हेतौ इति तत्र अव्याप्तिः वारयितुं शक्यते खलु इति चेत् इदं गौरवं भवति कुतः तत्र स्वरूपसम्बन्धरूप अवच्छेदकत्वं विवक्ष्यते चेत् तर्हि गौरवं नास्ति परन्तु एतादृश गौरवं तत्र अस्ति इति उक्त्वा तदनन्तरं तत्र अव्याप्तिवारणं कुतः करणीयं नाम तत्र अग्रे पुनः तत्र केवलान्वयिनी अव्याप्तिः प्रदर्श्यते एव अतः इदं लक्षणं त्यक्तव्यमेव भवति तर्हि निखिलदोषोद्धारः अत्र अनावश्यकः वर्तते तदर्थं गौरवम् अपि अनुसरणीयम् इति तु नास्ति इति तर्हि इदानीं दीथितिकाराणाम् अयमेव आशयः अत्रैव अव्याप्तिः भवति तर्हि अव्याप्तिवारणार्थं पञ्चमलक्षणं प्रति गतम् इति केचित्काराणाम् एवं पूर्वपक्षः वर्तते परन्तु इदं सम्यक् नास्ति तत्र लाघवम् अनुसृत्यापि अव्याप्तिः वारयितुं शक्यते इति कथं तत्र यथा विषयिता तत्र किं संयोगादिरूप व्यतिकरणसम्बन्धावच्छिन्न प्रतियोगिताकः अभावः हेत्वभावः प्रसिद्ध्यति तद्वत् तत्र कालिकसम्बन्धावच्छिन्न प्रतियोगिताक वन्यभावान्यत्वविशिष्ट वन्यभावाभावः हेत्वभावत्वेन स्वीकर्तुं शक्यते तादृश अभावीय प्रतियोगितावच्छेदकसम्बन्धः कालिकसम्बन्धः स च स्वरूपसम्बन्धातिरिक्तसम्बन्धः इत्यतः अयम् अभावः अतिरिक्तः एव भवति एवञ्च एतादृश अभावः कालं विहाय सर्वत्रापि वर्तते इत्यतः साध्याभावाधिकरण यावद्विपक्षवृत्तिरपि भवति तत्प्रतियोगित्वं हेतौ अस्ति इत्यतः अत्र अव्याप्तिः वारयितुं शक्यते एव अतः केचित्काराणाम् अभिप्रायः समीचीनः नास्ति इति एवमेव एतेन इतोपि पक्षः खण्डितः भवति तत्र तेषाम् अभिप्रायः एवं वर्तते सकलशब्दस्य व्यापकत्वार्थकतया तैः किम् अव्याप्तिः तत्र प्रदर्श्यते तत्र आदौ लक्षणम् एवं वर्तते तेषाम् अभिप्रायेण साध्याभाव व्यापकीभूत अभाव प्रतियोगित्वम् इति तर्हि पर्वतो वह्निमान् धूमादित्यत्र समन्वयः साध्याभावः वह्न्यभावः साध्याभाव व्यापकीभूतः यः अभावः इत्युक्ते धूमाभावः तत् प्रतियोगित्वं धूमे इति तत्र अव्याप्तिः नास्ति एवं धूमवान् वह्नेः इत्यत्र अतिव्याप्तिरपि नास्ति साध्यं धूमाभावः तद् व्यापकीभूत अभावः वह्न्यभावः न भवति कुतः यत्र यत्र धूमाभावे तत्र अयोगोलके वह्निरेव वर्तते न तु वह्न्यभावः अतः व्यापकीभूत अभावः उदासीन अभावः तत् प्रतियोगित्वम् उदासीने न तु वह्नौ इत्यतः तत्र अतिव्याप्तिरपि नास्ति तर्हि अधुना एवं लक्षणम् अनुस्रियते चेत् तर्हि तत्र किम् एवं तेषाम् अभिप्रायः इदानीं तत्र धूमवान् वह्नेः इत्यत्र अतिव्याप्तिः नास्ति इति उक्तं परन्तु तत्र अतिव्याप्तिः प्रदर्शयितुं शक्यते कथं धूमाभावः साध्याभावः तद् व्यापकीभूतः अभावः इत्युक्ते प्रमेयत्वेन रूपेण वह्न्यभावः तत्र स्वीकर्तुं शक्यते यत्र यत्र धूमाभावः तत्र तत्र प्रमेयत्वं तु वर्तते तर्हि प्रमेयत्वरूपेण वह्न्यभावः अपि तत्र वर्तते इत्यतः धूमाभाव व्यापकाभावः वह्न्यभावः भवति तत् प्रतियोगित्वं वह्नौ इत्यतः तत्र अतिव्याप्तिः अतः अतिव्याप्तिवारणार्थम् एवं वक्तव्यं साध्याभाव व्यापकतावच्छेदकं यत् यद्रूपावच्छिन्न प्रतियोगिताकाभावत्वं तद्रूपवत्वम् इति तर्हि साध्याभावः धूमाभावः धूमाभाव व्यापकतावच्छेदकं भवेत् यद्रूपावच्छिन्न प्रतियोगिताकाभावत्वं यद्रूपपदेन हेतुतावच्छेदकं स्वीकर्तव्यं तर्हि अत्र हेतुतावच्छेदकं वह्नित्वं वह्नित्वावच्छिन्न प्रतियोगिताकाभावत्वं यद्रूपावच्छिन्न प्रतियोगिताकाभावत्वं भवति साध्याभावः धूमाभावः तदधिकरणम् अयोगोलकं तद्वृत्तिः यः अभावः इति चेत् तत्र वह्न्यभावाभावः स्वीकर्तुं न शक्यते अयोगोलके वह्नेः सत्त्वात् तर्हि तत्र उदासीन कश्चन अभावः घटाभावाभावः स्वीकर्तुं शक्यते क्षम्यतां तत्र अयोगोलकवृत्तिः यः अभावः इत्यनेन
स्वीकर्तुं शक्यते तत्र अयोगोलके वह्नेः सत्त्वात्। तर्हि तत्र तादृश अभावीय प्रतियोगी भवति वह्न्यभावः, प्रतियोगितावच्छेदकं वह्नित्वावच्छिन्न प्रतियोगिताका भावत्वं नाम वह्न्यभावत्वं भवति। तर्हि प्रतियोगिता अनवच्छेदकं यद्रूपावच्छिन्न प्रतियोगिताका भावत्वे नास्ति। अतः साध्याभाव व्यापकतावच्छेदकं न जातं यद्रूपावच्छिन्न प्रतियोगिताका भावत्वम् इत्यतः धूमवान् वह्नेः इत्यत्र अधुना अतिव्याप्तिः नास्ति इति। परन्तु अत्र पर्वतो वह्निमान् धूमात् इत्यत्रैव पुनः अव्याप्तिः प्रदर्शयितुं शक्यते। साध्यं वह्निः, साध्याभावः वह्न्यभावः, तदधिकरणं ह्रदः, तद्वृत्तिः यः अभावः इत्यनेन धूमाभावाभावः स्वीकर्तुं न शक्यते धूमस्य असत्त्वात्। परन्तु कालिकसम्बन्धेन ह्रदे अपि धूमः वर्तते। तर्हि तादृश धूमाभावाभावः कालिकसम्बन्धेन ह्रदे वर्तते इत्यतः तद्वृत्तिः यः अभावः धूमाभावाभावः तत् प्रतियोगी धूमाभावः प्रतियोगितावच्छेदकं धूमाभावत्वं नाम धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं। तर्हि यद्रूपावच्छिन्न प्रतियोगिताका भावत्वे धूमत्वावच्छिन्न प्रतियोगिताका भावत्वे साध्याभाव व्यापकतावच्छेदकत्वं नायातम् इत्यतः अव्याप्तिः। अतः अव्याप्तिवारणार्थं व्यापकता शरीरे वृत्तितायां हेतुतावच्छेदकसम्बन्धावच्छिन्नत्वं निवेशनीयम्। तर्हि साध्याभावः वह्न्यभावः, तदधिकरणं ह्रदः, तद्वृत्तिः कथं हेतुतावच्छेदकसम्बन्धेन वृत्तिः यः अभावः इत्युक्ते धूमाभावाभावः तत्र न भवति। हेतुतावच्छेदकसंयोगसम्बन्धेन धूमस्य ह्रदे असत्त्वात्। अतः तत्र कालिकसम्बन्धः तर्हि अधुना तत्र संयोगसम्बन्धेन यः अभावः तत्र वर्तते सः अभावः एव स्वीकर्तव्यः। तर्हि तद्वृत्तिः यः अभावः शैवालाभावाभावः, तत्प्रतियोगी शैवालाभावः, प्रतियोगितावच्छेदकं शैवालाभावत्वं नाम शैवालत्वावच्छिन्न प्रतियोगिताका भावत्वं, प्रतियोगिता अनवच्छेदकं यत् यद्रूपावच्छिन्न प्रतियोगिताका भावत्वं, धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं भवति। तद्रूपवत्वं धूमे अस्ति इत्यतः अत्र समन्वयः भवति। तर्हि पर्वतो वह्निमान् धूमात् इत्यत्र अधुना अव्याप्तिः नास्ति इति। परन्तु सत्तावान् जातेः इत्यत्र अधुना अव्याप्तिः भवत्येव। तत्र साध्याभावः सत्ताभावः, सत्ताभावस्य अधिकरणं सामान्यं भवति। तन्निरूपित हेतुतावच्छेदकसमवायसम्बन्धेन वृत्तित्वमेव अप्रसिद्धं भवति। अतः तत्र अव्याप्तिः भवति इत्यतः लक्षणम् एवं परिष्करणीयं भवति। साध्याभाव व्यापकतावच्छेदकं यत् यद्रूपावच्छिन्न प्रतियोगिताका भावत्वं। कीदृश यद्रूपावच्छिन्न प्रतियोगिताका भावत्वम् इति चेत् तत्र स्वावच्छिन्न अधिकरण भिन्नं यत् साध्याभावाधिकरणं तत्कं यत्स्वं तद्भिन्नत्वं यद्रूपावच्छिन्न प्रतियोगिताका भावत्वे अपेक्ष्यते। अत्र स्वपदेन आदौ तत्र किं पर्वतो वह्निमान् धूमात् इत्यत्र समन्वयं करोमि। स्वपदेन धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं स्वीक्रियते चेत् तद्भिन्नत्वं यद्रूपावच्छिन्न प्रतियोगिताका भावत्वे नायाति। अतः स्वपदेन धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं स्वीकर्तुं न शक्यते इति प्रदर्शनीयम्। स्वपदेन धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं यदि स्वीक्रियते तर्हि स्वावच्छिन्नः धूमाभावः भवति। तस्य अनधिकरणं यत् साध्याभावाधिकरणं तदपि हेतुमत्ता ज्ञानं प्रति हेत्वभाववत्ताग्रहः यादृशसम्बन्धेन प्रतिबन्धकः तादृशसम्बन्धेन एव स्वावच्छिन्न अधिकरण भिन्नं भवेत् साध्याभावाधिकरणम्। अत्र हेतुमत्ता ज्ञानम् इति चेत् धूमवान् पर्वतः इति ज्ञानं, संयोगेन धूमवान् पर्वतः इति ज्ञानं, तादृशज्ञानं प्रति स्वरूपेण धूमाभाववान् पर्वतः इति ज्ञानं प्रतिबन्धकं भवति। तर्हि अत्र एतादृशसम्बन्धः स्वरूपसम्बन्धः भवति। तेन सम्बन्धेन स्वावच्छिन्नः नाम धूमाभावः तस्य अनधिकरणं भवेत् साध्याभावाधिकरणं। साध्याभावः वन्यभावः, तदधिकरणं ह्रदः। तत् साध्याभावस्य अधिकरणमेव भवति। किं वन्यभावस्य अधिकरणमेव भवति ह्रदः, न तु अनधिकरणम् इत्यतः स्वपदेन धूमत्वावच्छिन्न प्रतियोगिताका भावत्वं गृहीतुं न शक्यते। तर्हि घटत्वावच्छिन्न प्रतियोगिताका भावत्वं स्वीकर्तुं शक्यते। स्वावच्छिन्नः घटाभावः, तदनधिकरणं यत् साध्याभावाधिकरणं ह्रदः, तत्कं यत् स्वम्
प्रतियोगिताकाभावत्वं तद्भिन्नत्वं किं तत्कथं यत् स्वम् इत्युक्ते घटत्वावच्छिन्नप्रतियोगिताकाभावत्वं तद्भिन्नत्वं धूमत्वावच्छिन्नप्रतियोगिताकाभावत्वे वर्तते इत्यतः तद्रूपवत्वं धूमे इति तत्र समन्वयः एवं भवति। तर्हि सत्तावान् जातेः इत्यत्रापि अधुना अव्याप्तिः नास्ति। कथं तत्र साध्यं सत्ता, साध्याभावः सत्ताभावः, तद्वृत्तिः साध्याभावस्य अधिकरणं सामान्यं, तद्वृत्तिः यः अभावः इत्युक्ते तत्र जातित्वावच्छिन्नप्रतियोगिताक जात्यभावाभावः स्वीकर्तुं न शक्यते सामान्ये जातेः असत्त्वात्। तर्हि उदासीन अभावः स्वीकर्तव्यः, घटाभावः, घटाभावाभावः तत् प्रतियोगी भवति तत्र सामान्यत्वाभावाभावः, तत् प्रतियोगी सामान्यत्वाभावः, प्रतियोगितावच्छेदकं सामान्यत्वाभावत्वे प्रतियोगिता अनवच्छेदकं यत् यद्रूपावच्छिन्न प्रतियोगिताकाभावत्वम् इति चेत् तत्र जातित्वावच्छिन्न प्रतियोगिताकाभावत्वं भवति। तर्हि तादृश जातित्वावच्छिन्न प्रतियोगिताकाभावत्वे अधुना साध्याभाव व्यापकतावच्छेदकत्वम् आयातम्। तत्र स्वावच्छिन्नाधिकरण भिन्न स्वावच्छिन्नाधिकरण भिन्न साध्याभावाधिकरणकं यत्स्वं तद् भिन्नत्वमपि प्रदर्शयितुं शक्यते। स्वपदेन जातित्वावच्छिन्न प्रतियोगिताकाभावत्वं तत्र स्वीकर्तुं न शक्यते। यदि स्वीक्रियते तर्हि तत्र जातित्वावच्छिन्न प्रतियोगिताकाभावत्वं स्वावच्छिन्नः जात्यभावः तद् अधिकरणमेव भवति साध्याभावाधिकरणं सामान्यम्। अतः तत्र क्षम्यताम्। तर्हि तत्र स्वपदेन जातित्वावच्छिन्न प्रतियोगिताकाभावत्वं तत्र स्वीकर्तुं न शक्यते। स्वावच्छिन्नः जात्यभावः भवति, तस्य अनधिकरणं न भवति साध्याभावाधिकरणम् इत्यतः स्वपदेन तत्र तत्र तर्हि जातित्वाभावत्वं स्वीकर्तव्यं भवति। स्वावच्छिन्नः अभावः इत्युक्ते जातित्वाभावः, तद् अनधिकरणं यत् साध्याभावाधिकरणं सामान्यं भवति तत् प्रतियोगिता तर्हि तत्कं यत्स्वम् इत्युक्ते जातित्वाभावत्वं तद् भिन्नत्वं जात्यभावत्वे वर्तते इत्यतः तत्र अधुना अव्याप्तिः तर्हि तत्र वर्तते। तद्रूपम् इत्युक्ते जात्यभावत्वं तद्वत्वं जातौ वर्तते इत्यतः तत्र अधुना अव्याप्तिः नास्ति। एवमेव प्रकृते निर्धूमत्वव्याप्ये वह्यभावे वह्यभावात् निर्धूमत्वव्याप्यवान् वह्यभावात् इत्यत्रापि अव्याप्तिः नास्ति। तत्र साध्याभावः निर्धूमत्वव्याप्याभावः, साध्याभावस्य अधिकरणं वह्यभावः, तद्वृत्तिः इदानीं किं तत्र यद्रूपावच्छिन्न प्रतियोगिताकाभावत्वं नाम वह्यभावत्वावच्छिन्न प्रतियोगिताकाभावत्वं तत्र साध्याभाव व्यापकतावच्छेदकत्वम् अधुना प्रदर्श्यते। साध्याभावः निर्धूमत्वव्याप्याभावः, तदधिकरणं तत्र पर्वतः, तद्वृत्तिः यः अभावः वह्यभावाभावाभावः स्वीकर्तुं न शक्यते। तत्र वह्यभावस्य किं पर्वते वह्यभावस्य असत्त्वात्। तर्हि घटाभावाभावः स्वीकर्तुं शक्यते, तत् प्रतियोगितावच्छेदकं घटाभावत्वं, प्रतियोगिता अनवच्छेदकं वह्यभावत्वं वह्यभावत्वावच्छिन्न प्रतियोगिताकाभावत्वं भवति इत्यतः तत्र वह्यभावत्वावच्छिन्न प्रतियोगिताकाभावत्वे साध्याभाव व्यापकतावच्छेदकत्वं वर्तते। एवञ्च स्वावच्छिन्नाधिकरण भिन्न साध्याभावाधिकरणकं यत्स्वं तद्भिन्नत्वमपि वर्तते। स्वपदेन वह्यभावत्वावच्छिन्न प्रतियोगिताकाभावत्वं यदि स्वीक्रियते स्वावच्छिन्नः वह्यभावः भवति। तादृश वह्यभावस्य वह्यभावस्य अनधिकरणं भवेत् साध्याभावाधिकरणं नाम पर्वतः, तदनधिकरणं न भवति इत्यतः स्वपदेन शैवालत्वावच्छिन्न
स्वीकर्तुं शक्यते स्वावच्छिन्नः शैवालाभावः तदनधिकरणं यत् साध्याभावाधिकरणं ह्रदः तत्कं यत् स्वं शैवालत्वावच्छिन्न प्रतियोगिताकाभावत्वं तद्भिन्नत्वं वन्यभावत्वावच्छिन्न प्रतियोगिताक वन्यभावत्वे वर्तते इत्यतः तद्रूपवत्वं वन्यभावे प्रदर्शयितुं शक्यते इत्यतः अत्र अव्याप्तिः नास्ति इति एतेषाम् आशयः। परन्तु अत्र एवम् उच्यते एवं रीत्या परिष्कारः क्रियते चेत् सर्वत्रापि एवं लक्षणपरिष्कारः कर्तुं शक्यते एव। परन्तु अत्र दीधितिकाराणाम् अभिप्रायः कः वर्तते इति चेत् व्यापकत्वार्थतया तत्र सकलशब्दः न प्रयुक्तः किन्तु साकल्यार्थेन एव वर्तते। तर्हि तादृशसाकल्यार्थेन एव तत्र साकल्यं विवक्षितम् इति यदि उच्यते तर्हि पूर्वोक्तरीत्या निर्धूमत्वव्याप्यवान् वन्यभावात् इत्यत्र अव्याप्तिः भवत्येव। अतः अव्याप्तिवारणार्थं चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणं प्रति गतम्। तर्हि पञ्चमलक्षणं साध्यवदन्य अवृत्तित्वम् इति वर्तते। साध्यं निर्धूमत्वव्याप्यं साध्याभावस्य अधिकरणं पर्वतः तन्निरूपितवृत्तित्वं वह्नौ वृत्तित्वाभावः वह्नभावे वर्तते। तत्र साध्यवदन्य अवृत्तित्वरूप लक्षणं तत्र समन्वेति इत्यतः तत्र चतुर्थलक्षणं परित्यज्य पञ्चमलक्षणगमने इदमेव बीजम् इति उच्यते। अस्तु साधुक्तं तत्र जगदीशमते तत्र साकल्यं तत्र साध्याभावे विशेषणं भवतु इति आशङ्क्य तत्र किञ्चित् समाधानम् अभिहितं तद् वक्तुं शक्यते वा? जगदीशमते एवम् इदानीं साकल्यं कुत्र कुत्र विशेषितं विशेषणरूपेण साध्याभाववती च तत्र साध्याभावे कुतः न निवेशितं? किम् साध्याभाववती साकल्यविशेषणं दत्तं तत्र साध्याभाववती घटकीभूते साध्याभावे कुतः साकल्यविशेषणं न दत्तम् इत्यत्र प्रथमतः आशङ्कां कृत्वा किञ्चित् कारणम् उपन्यस्तं तद् वक्तुं शक्यते वा इति? यतोहि तत्र पदार्थत्रयं प्रतीयते खलु साध्यं साध्याभावः साध्याभाववान् तत्र साध्ये पुनः साध्याभाववती इति कृतं कुतः साध्याभावेन विशेषितम्? साध्याभावे कुतः न निवेशितम्? एवमेव साध्याभावे साकल्य विशेषितम् एव वर्तते खलु। नाम साध्याभावे साध्याभाववती च साकल्यं विशेषणम् इति उक्तम्। सत्यं साध्याभावे कुतः न विशेषणं? प्रथमतः साध्याभावः प्राप्यते अनन्तरं साध्याभाववान् खलु। तथा पृच्छते। एवं तत्र साध्याभाववती किं साध्याभावे सः प्रश्नः नास्ति सः न प्रश्नः साध्याभाववती इत्यत्र साध्याभावे कुतः न साकल्यम् इति विशेषणं दत्तम् इति प्रश्नः। प्रश्नः सम्यक्तया न। इदानीं साकल्यम् इति विशेषणं कुत्र वर्तते? साध्याभावे साध्याभाववती उभयत्रापि वर्तते। साध्ये साध्याभाववती एवं साध्ये साध्याभाववती। तर्हि साध्ये साध्याभाववती इति उभयत्र विशेषणं दत्तं। मध्ये साध्याभावे कुतः न विशेषितं साध्ये कुतः इति वा? न साध्याभावेपि विशेषणं दास्यन्तु इति प्रश्नः। साध्याभावे साकल्यं न निवेश्यते चेत् दोषः कः भवति तदानीं? तदानीं तदेव जगदीशमतानुसारेण साध्याभावे कुतः साकल्यमिति विशेषणं दत्तमिति आशङ्कां कृत्वा परिहारः दत्तः। सः वक्तुं शक्यते वा इति प्रश्नः कृतः। तत्र व्यभिचारिणे अतिव्याप्तिपरिहारार्थं साध्याभावे साकल्यविशेषणं देयम् इति तत्र अस्ति। व्यभिचारिणी अतिव्याप्तिपरिहारार्थम् अस्तु अस्तु चिन्ता नास्ति। अस्तु साधु कृतम्। अस्तु
यदि इतरे प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते। यदि अध्यक्षाणाम् अनुमतिरस्ति तर्हि अन्येपि आचार्याः अत्र उपस्थिताः सन्ति, तैः प्रश्नाः प्रष्टुं शक्यन्ते। अवश्यम्। सभायाम् अन्ये ये उपस्थिताः सन्ति भवन्तः अपि प्रश्नान् पृच्छन्तु इति निवेदनम्। प्रश्नाः न सन्ति चेत् अग्रे गन्तुं शक्यते। पयोजया विषयः सम्यक् निरूपितः। अग्रिमा विद्यते विष्णुप्रिया। तया तावत् मुक्तावल्यनुसारेण पक्षता विचारः निरूप्यते। श्रूयते वा? आं श्रूयते। श्रीगुरुभ्यो नमः। मुक्तावल्यनुसारेण पक्षता विचारः यथामति निरूप्यते। परामर्शस्य कारणं व्याप्तिज्ञानं पक्षधर्मता च व्याप्तिः पक्षधर्मता च इत्युक्तं। तत्र पक्षधर्मता निरूपणानन्तरं व्याप्तिनिरूपणानन्तरं तदेककार्यकारित्वसङ्गत्या पक्षता निरूप्यते। इयं च पक्षता पूर्वपक्षानुसारेण त्रिधा विकल्पयितुं शक्या। तत्र साध्यसंशयपक्षता इति प्रथमः विकल्पः, सिद्ध्यभावपक्षः इति द्वितीयः, सृषाधैषा पक्षता इति तृतीयः विकल्पः। एताः तिस्रः अपि पक्षताः क्वचित् व्यभिचरिताः इत्येतोः सिद्धान्तपक्षता आश्रियते। तत्र व्यभिचारः इत्थं निरूप्यते। साध्यसंशयपक्षता इति पक्षता स्वीकार्ये सति यद्यपि पर्वतो वह्निमान् इत्यत्र पर्वतो वह्निमान् इत्यनुमितेः प्राक् पर्वतो वह्निमान् न वा इति साध्यविषयकसंशयस्य सत्वात् तदुत्तरं धूमदर्शनेन एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति विधया व्याप्तिस्मरणेन च परामर्शात् अन्वितिर्जायते। तथापि गगनं गृहमध्यस्थपुरुषस्य गणगर्जनश्रवणोत्तरं गगनं मेघवत् इति यत्र अनुमितिर्जायते। तत्र गगनं मेघवत् इत्यनुमितेः प्राक् गगनं मेघवन् न वा इति संशयः नास्ति इत्येतोः पक्षतारूपकारणाभावेपि गगनं मेघवत् इति अनुमितिरूपकार्यस्य उत्पत्तेः तत्र व्यतिरेकव्यभिचारदोषः वर्तते। एवमेव यत्र सिद्ध्यभावपक्षता इति स्वीक्रियते तत्र पर्वतो वह्निमान् इत्यत्र पर्वतो वह्निमान् इत्यनुमितेः प्राक् पक्षे साध्यवत्तानिश्चयरूप सिद्धिर्नास्ति, नाम पर्वतो वह्निमान् इति सिद्धिः नास्ति इति कृत्वा तत्र समन्वयः यद्यपि जायते तथापि यदा तावत् पर्वते वह्निनिमित्तिर्मे जायताम् इति शिशाधैषा वर्तते तदा तावत् सिद्धिसत्त्वेपि नाम सिद्ध्यभावरूपपक्षता विरहेपि पर्वतो वह्निमान् इति अनुमितिर्जायते। कुतः इति चेत् इच्छाघटितसामग्री सर्वतः प्रबला इति न्यायात् अत्र पर्वते वह्निनिमित्तिर्मे जायताम् इति इच्छायाः सत्वात् सिद्धिसत्त्वेपि तत्र अनुमितिर्जायते इति कृत्वा पक्षता सिद्ध्यभावरूपपक्षता रूपकारणाभावेपि अनुमितिरूपकार्योत्पत्तिर्जायते। ततः परं अतः शिशाधैषा पक्षता भवतु इति चेत् पर्वतो वह्निमान् इति अनुमितेः प्राक् पर्वतो वह्निमान् इति अनुमितिर्मे जायताम् इति शिशाधैषायाः सत्वात् पक्षतायाः सत्वं वर्तते, ततः अनुमितिर्जायते इति यद्यपि पक्षता संज्ञः तथापि गगनं मेघवद् इत्यत्र गगनं मेघवद् इत्यनुमितेः प्राक् तादृशशिशाधैषायाः सत्वात्
तत्रापि व्यतिरेकव्यभिचारः वर्तते इति कृत्वा एताः तिस्रः अपि पक्षताः स्वीकर्तुम् अयोग्याः वर्तन्ते इति सिद्धान्तपक्षता अनुश्रियते। सिद्धान्तपक्षता तावत् शिशाधैषा विरह विशिष्ट सिद्ध्यभावः पक्षता इति पक्षता स्वीक्रियते। पूर्वोक्तस्थलेषु अस्याः सिद्धान्तपक्षतायाः व्यभिचारः नास्ति। कथम् इति चेत् आदौ पर्वतो वह्निमान् इत्यत्र तदनुमितेः प्राक् शिशाधैषा नास्ति नाम शिशाधैषा विरहरूपविशेषणं वर्तते, सिद्धिश्च नास्ति इति कृत्वा तत्र शिशाधैषा विरहविशिष्टसिद्ध्यभावस्य विशिष्टस्य सत्वात् पर्वतो वह्निमान् इति अनुमितिर्जायते। एवमेव गगनं मेघवत् इत्यत्र शिशाधैषा नास्ति पुनः सिद्धिश्च नास्ति इति कृत्वा तत्र विशेष्याभावप्रयुक्तविशिष्टाभावः वर्तते। नाम शिशाधैषा विरहरूपविशेषणं वर्तते, सिद्धिरूपविशेष्यं नास्ति इति कृत्वा विशेष्याभावप्रयुक्तविशिष्टाभावः वर्तते। अतः तत्र अनुमिति पक्षता सत्वात् अनुमितिर्जायते इति समन्वयः। अतः इयं च पक्षता कुत्रापि न व्यभिचरिता इत्येतोः इयं पक्षता साधीयसी इति स्वीकर्तुं शक्यते इति अस्याः पक्षतायाः साधनं चतुर्धा निरूपयितुं शक्यते। तच्च एवं यत्र तावत् सिद्धिर्नास्ति तत्र शिशाधैषायां सत्याम् असत्यामपि पक्षता इत्युच्यते। नाम सिद्धिर्नास्ति शिशाधैषा वर्तते इति चेत् शिशाधैषा विरहरूपविशेषणं नास्ति, सिद्धिश्च नास्ति इत्येतोः भयाभावप्रयुक्तविशिष्टाभावः वर्तते इत्यतः पक्षता सम्पत्तिर्जायते, तदुत्तरम् अनुमितिर्जायते। यत्र तावत् सिद्धिर्नास्ति शिशाधैषा नास्ति तत्र शिशाधैषा वर्तते, तत्र शिशाधैषा विरहरूपविशेषणं नास्ति इत्येतोः विशेषणाभावप्रयुक्तविशिष्टाभावः वर्तते। एवमेव यत्र तावत् शिशाधैषा वर्तते तत्र सिद्धौ सत्याम् असत्यामपि पक्षता इत्युच्यते। तत्र तावत् शिशाधैषा सत्त्वे सिद्धिसत्त्वे शिशाधैषा विरहरूपविशेषणं नास्ति, सिद्धिरूपविशेष्यं वर्तते इति कृत्वा विशेष्याभावप्रयुक्तविशिष्टाभावः वर्तते। यत्र तावत् शिशाधैषा नास्ति सिद्धिश्च नास्ति तत्र सिद्धिरूपविशेष्यं नास्ति इति कृत्वा विशेष्याभावप्रयुक्तविशिष्टाभावः वर्तते। एवमेव यत्र शिशाधैषा नास्ति सिद्धिश्च वर्तते तत्र विशिष्टमेव प्रतिबन्धकं वर्तते इति कृत्वा अनुमितिसम्पत्तिः न जायते, अनुमितिश्च पक्षतासम्पत्तिः न जायते, अनुमितिश्च जायते इति कृत्वा समन्वयः। अत्र पूर्वपक्षी आशङ्कते यत् अत्र सिद्ध्यभावः विशिष्टः स्वीकृतः, नाम शिशाधैषा विरहविशिष्टः सिद्ध्यभावः स्वीकृतः। अत्र सिद्ध्यभावविशेषणं व्यर्थम्। कुतः इति चेत् नैयायिकानां नियमद्वयं वर्तते। योग्यविभुविशेषगुणानां यौगपद्यनिषेधात् इति एकः नियमः, पुनः ज्ञानस्य क्षणिकत्वं च नैयायिकैः अङ्गीकृतं वर्तते। अतः यदि शिशाधैषा विरहविशेषणं विशेषणस्य सार्थक्यं वक्तव्यं तर्हि परामर्शः सिद्धिश्च युगपद् भवेताम्, तत्तु न सम्भवति इत्येतोः अत्र शिशाधैषा विरहरूपविशेषणं व्यर्थम् इति आशङ्कते। तथा सति तत्र व्यर्थतायाः स्थलत्रयम् इत्थं प्रदर्श्यते। यत्र तावत् परामर्शः सिद्धिः शिशाधैषा इति वर्तते तत्र शिशाधैषा काले परामर्शस्य असत्वात् कारणाभावादेव अनुमितिरूपकार्यं न जायते इत्येतोः तत्र शिशाधैषा विरहरूपविशेषणं व्यर्थम्। द्वितीयः कल्पः इत्थं वर्तते यत् यत्र तावत् आदौ सिद्धिः तदुत्तरं परामर्शः ततः परं शिशाधैषा इति वर्तते, तत्र शिशाधैषा काले परामर्शरूपकारणं वर्तते, सिद्धिरूपप्रतिबन्धकं च नास्ति इत्येतोः कारणसत्वात् प्रतिबन्धकाभावादेव तत्र अनुमितिरूपकार्यं जायते। पुनश्च यत्र तावत् आदौ शिशाधैषा वर्तते ततः परं परामर्शः ततः परं सिद्धिः इति कल्पः वर्तते। तत्र सिद्धिकाले परामर्शस्य सत्वात्
कारणमस्ति तत्र सिद्धिकाले शिशादेशा